ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ वयं तत्र सहे साडस्सः इति सूत्रस्य अर्थं पठितवन्तः। साड्रूपस्य सहेः सस्य मूर्धन्यादेशः स्यात्। तुराषाट् तुराषाड् इति षत्वं कृत्वा रूपद्वयं प्रथमाविभक्तेः एकवचने अस्माभिः तत्र साधितम्। ततः तुरासाः तुरासाः तुराषाड्भ्याम् इत्यादीनि अन्यानि अपि रूपाणि तत्र सर्वासु विभक्तिषु अस्माभिः साधितानि, दृष्टानि, उच्चारितानि च। तदनन्तरं तुरासाः इति शब्दस्य व्युत्पत्तिविषये काचित् चर्चा मूले एव ग्रन्थकारेण कृता। तुरं सहते इत्यर्थे छन्दसि सः इति णुनिः प्रत्ययः भवति, परन्तु वेदे लोके तु तत्र युक्तिः प्रदर्शिता। साहयतेः क्विप् अर्थात् सः धातुः तस्मात् ण्यन्तात् अत्र क्विप् प्रत्ययः भवति। निलोपे अपृक्तलोपे च सति साहि इति धातुः नाम साह इति तस्य अवशिष्टं भवति। तुर इति उपपदे सति। अतः एवं प्रकारान्तरेण ण्यन्तः अयं प्रयोगः क्विबन्तश्च नाम ण्यन्तात् धातोः क्विपि अयं प्रयोगः कर्तुं शक्यः। तत्र णिप्रत्ययेन एव भाव्यम् इति नास्ति। अण्यन्तावस्थायां तु णिप्रत्ययेन एव भाव्यं, स च णिप्रत्ययः छन्दसि एव भवति, लोके न भवति इति तत्र उक्तं। तदनन्तरं तुर इत्यत्र रेफोत्तरवर्तीयः अकारः वर्तते, उपपदत्वेन यत् स्वीकृतं वर्तते तुर इति पदम् अथवा तुरम् इति पदं। तत्र शब्दः यः तुर इति तस्य रेफोत्तरवर्तिनः अकारस्य दीर्घविधानम् अपि तत्र ग्रन्थकारः उक्तवान्। अन्येषामपि दृश्यते इति पूर्वपदस्य दीर्घः इति। तत्तु कृत्सु पठिष्यते अस्माभिः, अन्येषामपि दृश्यते इति हकारान्तशब्दानां निरूपणं कृतं। तदनन्तरं वकारान्तशब्दानां सन्दर्भे तत्र सूत्रम् अस्माभिः पठितं दिव औत् इति। तत्र दिव् इति शब्दः अस्माभिः स्वीकृतः, तस्य दिवेर्डिविः इत्यादि औणादिकसूत्रमादाय अस्माभिः रूपसिद्धिः दृष्टा। ततः च तत्र अन्येषामपि दृश्यते नैव क्षन्तव्यः। दिव औत् इत्यस्य सूत्रार्थः दृष्टः। दिव् इति प्रातिपदिकस्य औत् स्यात् सौ परे, नाम सु यदा परतः भवति तदा दिव् इत्यस्य औत् इति आदेशः भवति। स च वकारस्य अन्त्यादेशः एव भवति। तत्र उक्तम् अल्विधित्वेन स्थानिवत्वाभावात् हल्ङ्याभ्यः इति सुलोपो न। नाम प्रकृते स्थानिवद्भावः न भवति, कुतः अल्विधिः वर्तते। अल्विधौ तु स्थानिवद्भावस्य निषेधः उच्यते। अतः सोर्लोपः अत्र न प्रवर्तते इति तत्र अस्माभिः पठितं। सुद्यौः सुदिवौ सुदिवः सुदिवं सुदिवौ इत्यादीनि रूपाणि सुटिपरतः साधितानि, अर्थात् सु औजस् अम् औट् इति पञ्चसु
प्रत्ययेषु परेषु इमानि रूपाणि साधितानि। ततः तत्र शसादौ परतः नैव आम् सत्यं, शसादौ परतः कश्चन विशेषः अत्र अपेक्षितः इति कृत्वा अग्रिमं सूत्रम् अस्माभिः तत्र आरब्धं। तत्र सूत्रम् अस्माभिः आरब्धं दिव उत्। अस्य सूत्रस्य अर्थविषये काचित् चर्चा अद्य अपि कर्तव्या वर्तते, यद्यपि गतपाठे अस्माभिः इदं सूत्रम् आरब्धमस्ति। गतपाठे एकः दोषः मया उक्तः, सः परिष्करणीयः भवद्भिः सुधीभिः श्रोतृभिः। भ्रमवशात् दिव उत् इति सूत्रं सप्तमाध्यायस्थं कथितवान्, तथा नास्ति। षष्ठाध्यायस्य एव इदं सूत्रं वर्तते। षष्ठाध्यायस्य प्रथमपादस्य 31-अधिकशततमं सूत्रं वर्तते। मया षट्चतुर्भ्यश्च इति सूत्रस्य सङ्ख्यां पश्यता भ्रमवशात् तथा उक्तम्, अतः सः अंशः एकः भवद्भिः परिष्करणीयः। अस्तु, गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। सुदिवाविधि अजादिषु सुदिवशब्दः अविकृत एव इति भावः अजादिषु, नाम अजादिविभक्तिः यदा परतः भवति तदा। ततः उक्तं भ्यामादौ हलिविशेषमाह दिव उत् अन्तादेश इति अलोन्त्यसूत्रलभ्यं पदान्त इति मूले तत्र सूत्रार्थः दृष्टः अस्माभिः। दिवः अन्तादेशः उकारः स्यात् पदान्ते, नाम पदान्ते परतः एव, नाम पदान्ते सत्येव। यदि सः दिवः वकारः स्यात्, तस्य वकारस्य तदा उदादेशः भविष्यति। पदान्तत्वञ्च हलादिविभक्तौ परतः एव लप्स्यते स्वादिषु सर्वनामस्थाने। अजादिविभक्तिः यदा परतः भविष्यति तदा तु पदसंज्ञायाः भसंज्ञया बाधः भविष्यति एवं किल। अतः तत्र अयं विशेषः अस्माभिः तत्र आरब्धः वर्तते। एतावान् भागः अस्माभिः गते पाठे पठितः। अयञ्च अष्टमः पाठः अस्य प्रकरणस्य सम्पन्नः। अधुना तावत् नवमः पाठः प्रकरणस्य अस्य अस्माकं क्रमे तत्र भवति आरब्धः। किं कथयति व्याख्याता अग्रे इति चेत्, पदान्तात् इत्यनुवृत्तं सप्तम्या विपरिणम्यते इति भावः। नाम एङ्गः पदान्तादति इत्यस्मात् सूत्रात् पदान्तात् इत्यनुवर्तते इति तु गतपाठे उक्तमेव। तत्र पञ्चम्यन्तं वर्तते तत्पदं पदान्तादिति प्रकृते तु सप्तम्यन्ततया अनुवर्तते इति तत्र उच्यते। अग्रे कथयति उतस्तपरत्वं तु, नाम उतः इत्यत्र तपरकरणत्वं विहितं खलु दिव उत् इति। कुतः दिव उः इत्येव खलु वक्तुं शक्यते स्म। कथयति भाव्यमानः उकारः सवर्णग्राहकः इति ज्ञापनार्थम् इति तित्स्वरितमिति सूत्रे भाष्ये स्पष्टम्। नाम भाव्यमानः उकारः यः वर्तते सः सवर्णग्राहकः भवति। नाम स्वस्य सवर्णस्य ग्राहकः क्वचित् भवति। भाव्यमानानां सवर्णानां ग्रहणं भवति, भाव्यमानानां सवर्णानां ग्रहणं न भवति इति परिभाषात्वेन एव तत्र विचारः क्रियते। एषा परिभाषा कदाचित् पूर्वं कस्मिंश्चित् प्रसङ्गे व्याख्यायाम् अस्माभिः चर्चिता। अग्रे मूले क्वचित् यदि आगमिष्यति तदा चर्चयिष्यते, परन्तु उकारविषये तत्र उच्यमानं वर्तते।
यत् भाव्यमानः उकारः सवर्णग्राहकः भवति इति ज्ञापनाय प्रकृते तपरत्वं कृतं वर्तते इति भाष्यकारः तत्र तित्स्वरितम् इति सूत्रे भाष्ये कथयति इति। तत्र भाव्यमानानां नाम विधीयमानानाम् इति अर्थः भवति। परन्तु प्रकृते विधीयमानः यः उकारः वर्तते सः सवर्णस्य ग्राहकः भवति इति उक्त्वा किं प्रयोजनं साध्यते, किं लक्ष्यं साध्यते इति तु अस्माकं अनुपदमेव अग्रे स्पष्टी भविष्यति। कदाचित् स्वरप्रकरणे तित्स्वरितम् इत्यादिषु एषा चर्चा आगच्छेत्, परन्तु सद्यः तु वयं तस्यां चर्चायां प्रवेशं न कुर्वन्तः स्मः। अत्र तप्रकरणस्य किञ्चित् प्रयोजनं भाष्योक्तं स्मारितं वर्तते। यतोहि अत्र स्वतः एव बुद्धौ प्रश्नः उत्पद्येत, यतः अयं दिवः उ इति एतावदपि सूत्रं यदि क्रियते तर्हि इदम् उ यद् वर्तते तत् तस्य विधीयमानत्वं भवत्येव खलु। अतः विधीयमानत्वेन अणुदितसवर्णस्य च प्रत्ययः इत्यत्र उक्तरीत्या अयम् उकारः सवर्णिनां ग्रहणं न कुर्यादेव, तथापि अत्र तप्रकरणं कृतं वर्तते। किमर्थं? व्यर्थं खलु। अतः तथा न, व्यर्थं नास्ति। अत्र किञ्चन प्रयोजनं भाष्यकारेण उक्तं वर्तते। क्वचिद् अयम् उकारः सवर्णग्राहकः भवति इति ज्ञापनाय। तत् क्वचिद् नाम क्व? यद्यपि क्वचित् इति अत्र नोक्तम्, अत्र तु भाव्यमानः उकारः सवर्णग्राहकः भवति इत्येव उक्तं वर्तते। तर्हि तल्लक्ष्यं किं? तत्तु तत्रत्यं भाष्यं दृष्ट्वा एव अस्माभिः स्पष्टीकर्तुं शक्यते। अस्तु, अयं प्रसङ्गः यदा अग्रे उपस्थितः भविष्यति, उकारः सवर्णग्राहकः भवति, विधीयमानोऽपि उकारः सवर्णग्राहकः भवति, तत्र किं प्रयोजनं, किं लक्ष्यम् इति सर्वं वयं गच्छता कालेन तत्र उपस्थिते सन्दर्भे ज्ञास्यामः। सद्यः एतावत् पर्याप्तम्। अत्र अग्रे तर्हि तृतीयाविभक्तेः एकवचनस्य रूपं तु साधितम् अस्माभिः, सुदिवः इति। द्विवचने भ्यां प्रत्ययः परतः भवति। भ्यां परतः भवति, तस्मात् सुदिव् इत्यस्य तत्र पदसंज्ञा भवति स्वादिषु सर्वनामस्थाने इत्यनेन पदसंज्ञायाः बाधोऽपि अत्र न भवति, यतोहि यजादिप्रत्ययः परतः नास्ति। अतः वकारस्य उकारः भवति। तदेव कथयति व्याख्याता, वकारस्य उत्वे इकारस्य यण इति। दि उ भ्यां, दि उ इत्यनयोः यणं भवति इको यणचि इत्यनेन द्युभ्याम् इति रूपं द्विवचने सिद्धं भवति। क्षन्तव्यः, सुद्युभ्यां, द्युभ्याम् इति न, सुद्युभ्यां। ततश्च बहुवचने प्रकृते सुद्युभिः इति च प्रयोगः भवति, भिसि परतः। कथयति व्याख्याता, अत्र उकारस्य हलः इति दीर्घस्तु न, सुद्युभ्याम् इत्यत्र एवं किल। हलः इति सूत्रं वर्तते किल, तेन सूत्रेण किमुच्यते इति चेत् अङ्गावयवात् हलः यदुत्तरं सम्प्रसारणं, नाम व्यञ्जनात् अङ्गस्य अवयवभूतं भवेत् व्यञ्जनम्, अङ्गावयवात् हलः परं यत् सम्प्रसारणं तस्य दीर्घः भवति। जीनः इत्यादीनि रूपाणि तत्र साध्यन्ते। तद् अत्र कथयन्नस्ति, नाम वकारस्य उ इति जातं वर्तते खलु, तर्हि इकः यण इतिवत् एषा स्थितिः जाता वर्तते। इकः यण तु सम्प्रसारणं भवति, अतः हलः इत्यस्य निमित्तमत्र लभ्यमानं वर्तते। अतः यथा जीनः इत्यादिषु दीर्घः क्रियते, तद्वत् प्रकृते अपि द्यु इत्यत्र
किमुच्यते पश्यन्तु वकारस्य उत्वे इकारस्य क्षन्तव्यः अत्र उकारस्य हलः इति दीर्घस्तु न नाम सम्प्रसारणत्वेन लब्धः यः उकारः तस्य हलः इत्यनेन दीर्घः स्यात् द्यूभ्याम् इति रूपं स्यात् इति तु न भवति इत्युच्यते। कुतः कथ्यते वकारस्थाने उकारस्य सम्प्रसारणत्व अनवसायात् इति। एवं खलु नाम वकारस्थाने उकारस्य नाम वकारस्य स्थाने उकारः यः अत्र विहितः वर्तते तस्य सम्प्रसारणत्वस्य प्रकृते अनवसायः वर्तते। अनवसायः नाम अनिश्चयः वर्तते। अवसायो नाम निश्चयः, अनवसायो नाम अनिश्चयः वर्तते। अर्थात् दिव उत् इत्यनेन प्रकृते दिवः वकारस्य उकारादेशः यः क्रियते तत् सम्प्रसारणम् अस्ति इति कथम् उच्यते? आम्, तद्वत् अत्र स्थितिः वर्तते इति वयम् अङ्गीकुर्मः, तत्र क्लेशो नास्ति। यतः इकः यणः इक् इक् इति सम्प्रसारणं भवति इत्युच्यते, परन्तु अत्र विवक्षा एषा वर्तते यत् प्रकृते तत्र नाम सम्प्रसारणम् आदाय सम्प्रसारणम् इति शब्दमादाय सम्प्रसारणविधानं न कृतं वर्तते। यथा पूर्वम् अस्माभिः पठितं वाहः ऊठ् इति सम्प्रसारणं भवति, एवं किल। तद्वत् प्रकृते दिवः उत् इति सम्प्रसारणं भवति इति तु न किमपि उक्तं खलु, न च वक्तव्यस्य अपेक्षा वर्तते। यतः सम्प्रसारणम् इति नाम प्रदाय अयम् उदादेशः कर्तव्यः इति चेत् सः प्रयासः एव निष्प्रयोजकः। यतोहि सम्प्रसारणमाश्रित्य अत्र किमपि अन्यत् कार्यं सम्प्रसारणाच्च इत्यादिकं नैव कर्तव्यं वर्तते। अतः अनवसायः वर्तते, नाम सम्प्रसारणमत्र वर्तते इति निश्चितिः नास्ति। प्रत्युत इत्थमेव वर्तते यत् अत्र सम्प्रसारणं नास्ति। सम्प्रसारणशब्दम् उक्त्वा सम्प्रसारणं यदि विहितम् अस्ति तर्हि हलः इत्यस्य प्रवृत्तिः भवति इति वयं वक्तुं शक्नुमः। सम्प्रसारणम् इति शब्दम् अनुच्चार्य तद्वत् स्थितेः प्रकृते विधानम् एव वस्तुतः अनवसायः वर्तते। सम्प्रसारणत्वस्य अनवसायः वर्तते। यदि तु सम्प्रसारणं भवतु उत् इति यदि उक्तं स्यात् तर्हि तु हलः इत्यस्य प्रवृत्तिः भवितुम् अर्हति स्म, परन्तु दिवः उत् इति सम्प्रसारणं भवतु इति वक्तव्यस्य पार्थक्येन अपेक्षा नास्ति। वाह ऊठ् इत्यत्र तु अस्तु अङ्गीकुर्मः, परन्तु दिवः उत् इति विशेषेण सम्प्रसारणम् उत् इत्येव भवतु इति वक्तव्यस्यापि प्रयोजनं नास्ति। नाम यदि वयं चिन्तयामः सम्प्रसारणं कथयामः चेदपि इति कश्चन पक्षः यदि उपस्थाप्यते, यतोहि एतत्तु सुतरां ज्ञायते यद् वकारस्य उकारः इति सम्प्रसारणं भवति, ततः दिवस्सम्प्रसारणम् इति वा कथयति स्म, तावदेव। परन्तु तत्सर्वं निष्प्रयोजकं वर्तते। सम्प्रसारणस्य अत्र प्रसङ्गः एव नास्ति, सम्प्रसारणस्य अत्र प्रसङ्गः एव नास्ति इति कृत्वा हलः इत्यस्य सम्बन्धोऽपि अत्र न भवति। अतः द्यु इत्यत्र उकारस्य दीर्घः अपि न भवति इति कथयति। तदेव अत्र कथयन् अस्ति व्याख्याता अग्रे। सम्प्रसारणशब्देन विहितस्य एव यणस्थानिकस्य इकः सम्प्रसारणत्वात् इति यज्ञणः इति सूत्रे शब्देन्दुशेखरे स्पष्टम्। एवं खलु अयं विषयः चर्चितः एव अस्माभिः। सम्प्रसारणशब्देन सम्प्रसारणविधानं स्यात्। तादृशयणस्थानिकः यः इक् तस्य सम्प्रसारणत्वं भवति अथवा सम्प्रसारणम् इति संज्ञा भवति इति नागेशभट्टेन शब्देन्दुशेखरे प्रतिपादितं वर्तते। अतः
हलः इत्यनेन द्युभ्याम् इत्यादौ दीर्घः न शङ्कनीयः इति। अग्रे उच्यते इत्यादि इति मूले रूपद्वयं दत्तं सुद्युभ्यां सुद्युभिः तदनन्तरम् उक्तम् इत्यादि नाम इत्यादीनि अन्यानि अपि रूपाणि अत्र ज्ञातव्यानि। तर्हि चतुर्थीविभक्तेः एकवचनस्य रूपं व्याख्याता प्रस्तौति सुदिवे। एवं खलु प्रकृतिपदत्वं न लभ्यते अतः ङे प्रत्ययः तेन सह सम्मिलितः भवति तावदेव मूलशब्देन सह। सुदिवे द्विवचने सुद्युभ्यां पूर्वत् नाम उदादेशं विधाय, बहुवचने भ्यसि सति सुद्युभ्यः इति रूपम्। पञ्चमी विभक्तेः एकवचने सुदिवः, द्विवचने सुद्युभ्यां, बहुवचने सुद्युभ्यः। षष्ठी विभक्तेः एकवचने सुदिवः इत्येव, द्विवचने सुदिवोः, बहुवचने सुदिवां। सप्तमी विभक्तेः एकवचने सुदिवि, द्विवचने सुदिवोः, बहुवचने सुद्युषु इति च रूपं तत्र सिद्धं भवति। सम्बोधनस्य रूपाणि हे सुद्यौः, हे सुदिवौ, हे सुदिवः इत्यादीनि मन्ये गतपाठे अपि उक्तान्यासन्। अस्तु, भवतु नाम कथयति अग्रे व्याख्याता इति वान्ताः नाम एवं रीत्या एते वकारान्ताः शब्दाः तत्र सिद्धाः भवन्ति, अथवा वकारान्तेषु शब्देषु यः विशेषः सः एतावता सम्पन्नः भवति। समीचीनं। तत्र प्रत्याहारवर्णक्रमे नाम हल् इत्यत्र अग्रिमः वर्णः भवति रेफः अथवा रकारः अथवा रवर्णः। तद्विषये अग्रे उच्यते। अथ रेफान्ताः निरूप्यन्ते। रेफान्ताः सन्ति ये शब्दाः, तेषां निरूपणं क्रियते इति भावः। तत्र चतुरशब्दमादाय पुल्लिङ्गे विमर्शः इतः परं करिष्यते। कथयति व्याख्याता चतेरुरन् इति उणादिषु चतुर्शब्दः व्युत्पादितः नित्यबहुवचनान्तः। अयं शब्दः नित्यबहुवचनान्ततया प्रयुज्यते। कुतः? यतोहि संख्यावाचकः एषः शब्दः भवति। समीचीनं। तत्र चतेरुरन् नाम चतेः उरन्, चतेः तत्र रुरन् प्रत्ययः। चतुरः चतुर नैव, सत्यं सत्यं। चतेः उरन्, उरन् इति प्रत्ययः, रुरन् इति न, उरन् इति प्रत्ययः। अयम् औणादिकः उरन् इति प्रत्ययः भवति। चत् इति धातुः स्यात्, तस्मात् उरन्। चत् उरनः उर् अवशिष्यते, चत् उर्। तत्र रेफोत्रवर्ती अकारः नाम प्रत्यये उरन्, उरन्, रेफात् परतः यः अकारः सः उच्चारणार्थकः स्वीकर्तव्यः। उर्, चत् उर्, चतुर् इति रूपं सिद्धं भवति। समीचीनं। तत्र चत् याच्यायां चत् परिभाषणे एवं रीत्या धातुद्वयं दृश्यते। अथ तेषाम् अनेकार्थत्वात् भिन्नः अपि अर्थः स्वीकर्तुं शक्यते। तस्मात् उरनि चतुर् इति रेफान्तः शब्दः सिद्धः भवति। कथयति व्युत्पादितः नाम उणादिषु व्युत्पादितः नाम उरन् इति प्रत्ययः औणादिकप्रत्ययः वर्तते, तत्र व्युत्पाद्यते। अस्तु, अग्रे कथयति चत्वारः इति कथयति जसि रूपं। तर्हि नित्यबहुवचनान्तः अयं
शब्दः इति कृत्वा एकवचनं द्विवचनं तु अत्र न सम्बध्यते एव। समीचीनं। कथयति जसि रूपं चतुर्जस् इत्यवस्थायां कथयति चतुर्णुः रामदात्तः इति उकारात् आम् इति अस्माभिः पूर्वं पठितम् एव वर्तते। अतः चतु आ ऋ जस् उकारस्य यणिति भावः, यः उकारः वर्तते तस्य स्थाने यण् भवति, इको यणति। अतः चत्व आ ऋ अस् चत्वारस् सस्य ऋत्वविसर्गे सति चत्वारः इति प्रयोगः तत्र सिद्धः भवति। समीचीनं। ततः अग्रे द्वितीया बहुवचने चतुरः इति रूपं भवति। कथयति शसादौ सर्वनामस्थानत्वाभावान्नाम् एवं खलु। यतः सर्वनामस्थाने प्रत्यये परतः एव चतुरनुडोः रामदात्तः इति प्रवर्तते इति अनुडुः इति शब्दनिरूपणावसरे अस्माभिः पठितं खलु। अतः शसादौ शसादयः ये वर्तन्ते अग्रे ते तु सर्वनामस्थानसंज्ञां न भजन्ते इति कृत्वा तत्र तेषु परतः आम् न भविष्यति। अतः चतुर्षस् चतुरस् चतुरस् सस्य ऋत्वविसर्गे सति चतुरः इति द्वितीयायां रूपं भवति। समीचीनं। ततः आम् अत्र सम्बोधनं भवति वा न वा इति पश्यामः। हे चत्वारः इति भवितुम् अर्हेत, क्लेशो नास्ति। निषेधः भावे प्रवृत्तिः दर्शयितुं शक्या। अस्तु। ततः कथयति चतुर् आम् एषः अग्रे गतवान्। तृतीयाविभक्तेः नाम रूपं बहुवचनान्तमेव भवति, एकवचनं द्विवचनं तु नास्ति एव इति जानीमः। तत्र कथयति मूले कथयति चतुर्भिः किमपि नास्ति, भिसि परतः चतुर्भिः इति रूपं भविष्यति तावदेव। भ्यसि परतः चतुर्थ्यां चतुर्भ्यः, पञ्चमी परतः नाम भ्यसि परतः पञ्चम्यामपि चतुर्भ्यः इत्येव रूपं। षष्ठी बहुवचने अथवा षष्ठ्याम् अस्ति अत्र कश्चन विशेषः। तत्र कथयति व्याख्याता चतुर् आम् इति स्थिते ह्रस्वाद्यन्तत्वाभावात् नाम नुट् केभ्यः विधीयते इति चेत् ह्रस्वनद्यापो नुट् इति खलु कथयति। नुटि अप्राप्ते नाम अत्र ह्रस्वान्तः नास्ति। चतुर्शब्दः अयं तु रेफान्तः अस्ति। रेफान्तः अस्ति चेत् सुतरां ञन्तः वा नद्यन्तः वा आबन्तः वा अयं न सम्भवति। परन्तु नुट् अपेक्षितः अत्र। कथयति नुटि अप्राप्ते, नुट् विधायकं सूत्रम् अत्र कथयति अग्रे। तच्च भवति एवं षट् चतुर्भ्यश्च इति। एवं खलु प्रकृते सूत्रे द्वे पदे स्तः। षट् चतुर्भ्यः कथयति व्याख्याता। षट् चतुर्भ्यः इति पञ्चमी, नाम अत्र पञ्चमी विभक्तिः वर्तते, बहुवचनं च वर्तते। च इति अव्ययपदं भवति। तत्र षट् च चत्वारश्च, षट् चत्वारः तेषां नैव षट् च चत्वारश्च षट् चत्वारः तेभ्यः षट् चतुर्भ्यः इतरेतरयोगद्वन्द्वसमासः अत्र भवति। सम्यक्। अत्र किं किम् अनुवर्तते तद्व्याख्याता कथयन्नस्ति। आमि सर्वनाम्नः सुट् इत्यतः आमि इत्यनुवृत्तं षष्ठ्या विपरिणम्यते। नाम तत्र सप्तम्यन्तं वर्तते आमि, परन्तु अत्र षष्ठ्यन्ततया विपरिणामं स्वीकृत्य तद् अत्र लभ्यते व्याख्यानात्। कथयति षडिति षट् संज्ञकं गृह्यते, षणान्ता षट् इति अस्माभिः पूर्वं ज्ञातमेव वर्तते। अतः प्रकृते
षट् इत्यनेन षट्संज्ञकाः शब्दाः ग्राह्याः कथयति। न तु शशशब्दस्तु अत्र न गृह्यते। कुतः कथयति। कृत्रिमाकृत्रिमयोः इति न्यायात्। नाम कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव ग्रहणम् इति। एवं खलु। शश अकृत्रिमः वर्तते, अर्थात् स्वाभाव्येन परम्परया लब्धः कश्चन शब्दः वर्तते। षट् इति तु संज्ञा या वर्तते सा तु कृत्रिमा वर्तते, पाणिनिना कल्पिना क्षन्तव्यः, सूत्रकारेण पाणिनिना कल्पिता वर्तते। अतः तत्र एकः न्यायः अर्थात् परिभाषा एव वर्तते, कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव ग्रहणम्। अतः कृत्रिमा या संज्ञा वर्तते तस्याः षट् संज्ञायाः एव अत्र ग्रहणं भवति। न तु षट् चतुर्भ्यश्च इत्यत्र षट् इति दृष्ट्वा भवन्तः शश इति षष्ठीं संख्यां बोधयति यः शब्दः सः शब्दः अस्ति इति न चिन्तयन्तु। यतः इदम् अकृत्रिमं वर्तते। कृत्रिमं तु यतोहि शशशब्दः सूत्रकारेण न कृतः, सः तु पूर्वमेव लोके अस्ति, वैदिके वा लौकिके वा वाङ्मये अस्ति। सूत्रकारेण तु षट् संज्ञा कृता, अतः सा कृत्रिमा वर्तते। अतः प्रकृते कृत्रिमायाः एव ग्रहणं भवति इति। कृत्रिमायाः संज्ञायाः अथवा कृत्रिमस्य षट् संज्ञकस्य एव ग्रहणं भवति इति भावः तत्र। अग्रे कथयति। तदाह षट्संज्ञकेभ्यः इत्यादिना। मम सूत्रार्थम् उक्तवान् खलु मूले। षट्संज्ञकेभ्यः चतुरश्च। षट्संज्ञकानाम् उदाहरणं तु अग्रे आगमिष्यति। नकारान्ताः यत्र पठिष्यन्ते, पञ्चन् सप्तन् इत्यादि नकारान्ताः शब्दाः षट्संज्ञकाः यत्र पठिष्यन्ते तत्र तद्विषये चर्चा करिष्यते। सद्यः रेफान्तत्वात् चतुर्शब्दः पुरतः उपस्थितः वर्तते इति कृत्वा रेफान्तानां व्यवस्था उच्यमाना वर्तते। रेफान्तस्य अस्य शब्दस्य व्यवस्था उच्यमाना वर्तते। एवं किल। कथयति। आं सूत्रार्थः दृष्टः अस्माभिः। षट्संज्ञकेभ्यः चतुरश्च परस्य आमः नुट् स्यात्। नाम एतेभ्यः परतः यदा आम् यदि भवति तर्हि तस्य नुडागमः भवति। कथयति। नुटिटकारः इत उकारः उच्चारणार्थकः इति वयं पूर्वमपि रामाणाम् इत्यादिषु पठितवन्तः स्मः नुटः व्यवस्थाम्। अतः इदं जानीमः। कथयति। टित्वात् आद्यवयवः नाम नुट् टित् वर्तते, अतः यस्य उक्तः वर्तते तस्य आद्यवयवत्वेन अत्र आगत्य तिष्ठति इति अस्माभिः तत्र अवगन्तव्यम्। समीचीनम्। ततः का स्थितिः जाता। चतुर्नाम् इति स्थितिः जाता। णत्वं मूले कथयति। रसाभ्याम् इत्यनेन शेषः नाम रेफात् परतः साक्षात् अव्यवहितः अत्र नकारः वर्तते, अतः रसाभ्यां नोणः समानपदे इति इत्यनेन सूत्रेण एव अत्र णत्वं सम्भवति। अतः चतुर्णाम् इति तत्र रूपं सिद्धं भवति। समीचीनम्। इदानीं तत्र चतुर् इति शब्दात् सप्तमी विभक्तौ बहुवचने सुप् इति प्रत्ययः भवति। चतुर्सु। चतुर्सु इत्यवस्थायां तत्र षत्वं क्रियते आदेशप्रत्यययोः इत्यनेन वा न वा। यतोहि प्रकृते इणः परतः प्रत्ययावयवभूतः सकारः अस्ति एव, अतः तस्य षत्वे सति चतुर्षु इति रूपं सम्भवति। समीचीनम्। प्रकृते कश्चन विचारः
आरभ्यते। व्याख्याता कथयति द्वित्वमिति नाम तत्र शस्य द्वित्वे प्राप्ते इति अग्रे उक्तवान् सः, परन्तु ततः पूर्वम् अत्र सूत्रं किञ्चन उच्यमानं वर्तते। सूत्रं वर्तते रोः सुपि इति। रोः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। एवं खलु। सुपि इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं वर्तते। त्रैपादिकमिदं सूत्रम् अष्टमाध्याये वर्तते इति वयं पश्यन्तः स्मः एव। तत्र कथ्यते, नाम व्याख्यात्रा किमपि उच्यते वा इति पश्यामः। वस्तुतः व्याख्यात्रा तत्र एतस्मात् सूत्रात् पूर्वमपि कश्चन विचारः उच्यमानः वर्तते। तद् आदौ अस्माभिः पठनीयः सः विचारः। सत्यं चतुर्णाम् इति विषये एव उच्यमानम् अस्ति। मूले अपि सत्यं, मूले अपि अहमेव अग्रे भ्रमवशात् गतः आसम्, अतः तद् चतुर्णाम् इत्यत्र द्वित्वविषयकं विचारम् आदौ एव अत्र पश्यामः। तत्र उच्यते द्वित्वं व्याख्याता कथयति अचोरहाभ्याम् इति णकारस्य इति शेषः। चतुर्णां तत्र भवन्तः मूले द्रष्टुं शक्नुवन्ति, णकारद्वयं दृश्यते, अतः अचोरहाभ्यां द्वे इत्यनेन णकारस्य द्वित्वं क्रियते। एवं खलु। तर्हि चतुर्णाम् इति लभ्यते। चतुर्णाम् इति रूपं सिद्धं भवति। आम्, वयं जानीमः अचोरहाभ्यां द्वे इति द्वित्वं नित्यं नास्ति, विकल्पेन प्रवर्तते। एवं किल। अतः यतोहि तत्र न ह्यस्ति, हर्यनुभवः इत्यादिषु प्रयोगेषु अस्माभिः द्वित्वविकल्पः दृष्टः एव वर्तते। अतः एकणकारयुक्तं रूपम् अपि भवति चतुर्णां, द्विणकारयुक्तं रूपम् अपि द्वित्वपक्षे भवत्येव चतुर्णाम् इति। अत्र कश्चन विशेषः व्याख्यायाम् उक्तः वर्तते, सः अस्माभिः श्रोतव्यः। तदनन्तरमेव रोः सुपि इत्यत्र प्रवेशयिष्यति एषः ग्रन्थकारः, व्याख्याता स्वयमेव। अस्तु, कथयति द्वित्वस्य असिद्धत्वात् पूर्वं णत्वे कृते ततः णस्य द्वित्वम्। एवं खलु। तत्र त्रिपाद्यां द्वित्वविधायकं शास्त्रम् अचोरहाभ्यां द्वे इति परतः भवति, पूर्वं णत्वविधायकं शास्त्रं भवति। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति। सम्यक्। तर्हि तत्र उच्यते द्वित्वस्य असिद्धत्वात्, नाम द्वित्वं तु अत्र असिद्धं वर्तते, तस्य प्रवृत्तिः न भवति। कथयति पूर्वं णत्वे कृते, नाम पूर्वमत्र णत्वं क्रियते, ततः णस्य द्वित्वं। त्रिपाद्यां पूर्वं प्रति परशास्त्रस्य असिद्धत्वं स्यात्, परन्तु परशास्त्रं प्रति पूर्वशास्त्रं तु सिद्धमेव वर्तते खलु। अतः आदौ अत्र णत्वं भवति, तदनन्तरं णकारस्य द्वित्वं भवति, अतः णकारद्वयं तत्र पदे श्रूयते। एवं किल। अग्रे कथयति न च पूर्वत्रासिद्धीयमदुर्वचने, वस्तुतः अत्र पूर्वत्रासिद्धमदुर्वचने इत्युक्तं वर्तते। एवमपि वक्तुं शक्नुमः, परन्तु वस्तुतः एषा परिभाषा भवति।
सप्तविंशत्युत्तरशततमी एषा परिभाषा परिभाषेन्दुशेखरग्रन्थे पठ्यते। परन्तु अस्तु, इत्थमपि या उक्ता परिभाषा, तदापि अर्थस्तु अत्र न अपैति। तस्य अर्थस्य नाम विघातः न भवति। पूर्वत्रासिद्धीयमद्विर्वचने इत्यपि वक्तुं शक्नुमः। पूर्वत्रासिद्धमद्विर्वचने इत्यपि वयं तत्र वक्तुं शक्नुमः एव। कथयति इति पूर्वत्रासिद्धमद्विर्वचने इति निषेधः शङ्क्यः, नाम न शङ्क्यः, नाम सः निषेधः एकः। तस्य कः अर्थः इति चेत् तदेव कथयति। द्वित्वे कर्तव्ये अन्यत् असिद्धं न इति हि तदर्थम्। नाम द्वित्वे कर्तव्ये, नाम यदा द्वित्वं कर्तव्यं तदा द्वित्वं कृत्वा अन्यद् यद् वर्तते, प्रकृते द्वित्वम् अणत्वेन क्षन्तव्यः, अचोरः अभ्यां द्वे इत्यनेन कृतं। तर्हि अन्यद् यद् वर्तते, अन्यद् यद् भवति तस्य असिद्धत्वं भवति इति न। नाम णकारः णत्वमादौ भवतु, णत्वानन्तरमत्र अचोरहाभ्यां द्वे इति असिद्धं भवतु इति तथा न वक्तव्यं। यतोहि तस्य अर्थः कः इति आदौ अर्थः अवलोक्यतां। द्वित्वे कर्तव्ये, नाम द्वित्वप्रसङ्गे यत् अन्यत् किमपि यत् प्राप्यमाणं भवति तत् असिद्धं न भवति इति तस्य अर्थः भवति। तस्याः परिभाषायाः अर्थः भवति कस्याः पूर्वत्रासिद्धीयमद्विर्वचने अथवा पूर्वत्रासिद्धम् अद्विर्वचने, न द्विर्वचनम् अद्विर्वचनं, तस्मिन् अद्विर्वचने इति कथयति। नाम इति तस्याः परिभाषायाः अर्थः भवति। न तु द्वित्वस्यापि असिद्धत्वं न इति तदर्थः। नाम द्वित्वस्यापि असिद्धत्वं भवति इति तस्य अर्थः नास्ति। नाम णत्वे प्राप्ते द्वित्वम् असिद्धं स्यात्, सुतरां द्वित्वस्य प्रवृत्तिरेव न भवेत् पश्चात् इति अर्थः नास्ति। परन्तु द्वित्वे कर्तव्ये यत् अन्यत् किमपि प्राप्यमाणं भवति तद् असिद्धं न भवति इति तस्य वचनस्य, तस्याः परिभाषायाः अर्थः भवति। कथयति इति णत्वोत्तरम् एव द्वित्वम् इति भावः। अतः आदौ अत्र णत्वं भवति, तदनन्तरं द्वित्वाय अपि अवसरः लभ्यते इति। तस्य निवृत्तिः न भवति। अतः पूर्वत्रासिद्धमद्विर्वचनीये इति यदि वचनं भवन्तः जानन्ति, क्वचित् पठितवन्तः, तर्हि तेन प्रकृते नाम णत्वानन्तरं तत्र द्वित्वम् एव न स्यात् इति तु भवन्तः न चिन्तयन्तु। यदि जानन्ति, यदि न जानन्ति तर्हि विचारं शृण्वन्तु तावदेव इति परिभाषा वर्तते। एषा परिभाषा यदि क्वापि अग्रे मूले आगमिष्यति तर्हि, न मूलग्रन्थे, तर्हि इतोपि अस्याः अर्थविस्तारः करिष्यते। इतोपि वयं विस्तरेण इदं ज्ञास्यामः। सद्यः एव भवतां जिज्ञासा अस्ति, तर्हि परिभाषायाः सङ्ख्या मया उक्ता एव। परिभाषेन्दुशेखरग्रन्थे भवन्तः तत्र दोग्धा, द्रोग्धा, द्रोढा इत्यादिरूपाणि आदाय तत्र विस्तरेण विचारः नागेशभट्टेन श्रीमता कृतः वर्तते। तत्र भवन्तः द्रष्टुं शक्नुवन्ति। सद्यस्तु किञ्चित् परिचयः भवतु अध्येतॄणाम् इति व्याख्याता तावदेव अत्र उपस्थापितवान् वर्तते। परन्तु एतद् उपस्थापनव्याजेन पूर्वत्रासिद्धमद्विर्वचने इत्यस्य परिभाषायाः किञ्चित् अर्थमपि उक्तवान्। तस्य प्रवृत्तिः क्व इति तु नोक्तं, नाम एतेन किं लक्ष्यं साध्यते एतेन परिभाषावचनेन इति तु नोक्तं। तत् अनुपदमेव अग्रे स्फुटीभविष्यति। सद्यः तद्विषये चर्चा न क्रियते। समीचीनम्। अग्रे कथयति। आम्, इदमुक्तं खलु, न तु द्वित्वस्याप्यसिद्धत्वं न इति तदर्थः इति णत्वोत्तरमेव
द्वित्वमिति भावः। अस्तु अग्रे। आं तर्हि चतुर्णाम् इति षष्ठीबहुवचनस्य अधुना विचारः सम्पन्नः। अधुना बहुवचनं तत्र सप्तमीं प्रति आगच्छामः। कथयति चतुरस्सु अर्थात् सु अर्थात् सप्तमी बहुवचनं, न तु प्रथमा एकवचनं। तस्य पकारस्य इतसंज्ञायाः अनन्तरं सु इत्येव अवशिष्यते। अतः कथयति इति स्थिते रेफस्य विसर्गे प्राप्ते चतुर् इति यः वर्तते सः पदान्ते तत्र विसर्गः नाम रेफः पदस्य अन्ते वर्तते, अतः तस्य विसर्गः प्राप्तः खरवसानयोर्विसर्जनीयः इत्यनेन। एवं खलु रेफस्य विसर्गे प्राप्ते तत्र आरभ्यते सूत्रं रोः सुपि। रोः इति षष्ठ्यन्तं, सुपि इति सप्तम्यन्तं। रोः इत्यत्र रु इति मूलशब्दः भवति, सुपि इत्यत्र सुपि इति मूलशब्दः भवति। व्याख्याता कथयति खरि इत्यनुवृत्तेः सप्तमी बहुवचनम् एव अत्र सुपु इति, नाम खरवसानयोर्विसर्जनीयः इत्यस्मात् तत्र खरि इति अनुवर्तते। एवं खलु तर्हि तत्र कथयन्नस्ति इति अनुवृत्तेः सप्तमी बहुवचनम् एव अत्र सुपु भवति। प्रथमा एकवचनत्वं स्वीकर्तुं न शक्यते, सप्तमी बहुवचनत्वस्य एव अयं विषयः। कथं तत् खरि इति अनुवृत्ते सति भवति? यतोहि तत्र सुप्रत्ययः यः वर्तते प्रथमाविभक्तेः एकवचनस्थः सः तु यद्यपि असम्भवादपि न भवति। एवं किल? यतोहि नित्यबहुवचनान्तः चतुर् इति शब्दः। तर्हि खरि इति वचनसामर्थ्यात् अत्र बहुवचनान्तः एव अस्ति इति कथं ज्ञायते इति चेत् पश्यन्तु। नित्यबहुवचनान्तः अयं शब्दः। सुप् इति प्रत्ययं विहाय अन्ये ये प्रत्ययाः वर्तन्ते बहुवचने ते किं खरादयः वर्तन्ते वा? ख फ छ ठ थ च ट त क प श ष स एते वर्णाः खर् प्रत्याहारे वर्तन्ते। जस् नास्ति, अस् नास्ति, भिस् अस्ति वा? नास्ति खलु। भ्यस् नास्ति, भ्यस् नास्ति, आम् नास्ति। अवशिष्टः एकः एव यः खरादिः। कः? सः सुप्। अतः सप्तमी विभक्तेः बहुवचनम् एव अत्र ग्राह्यं, किञ्च एकवचनं तत्र असम्भवादपि न सम्भवति। अर्थात् एकवचनान्तः अयं चतुरशब्दः नैव प्रयुज्यते। एवं खलु? आम्, समासे प्रयुज्यते। समासस्य विषयः भिन्नः, समासचर्चा अत्र तु न क्रियमाणा वर्तते। सम्यक्। अतः तत्र इदं स्पष्टतायै उक्तवान् व्याख्याता। नाम खरि इत्यनुवृत्तेः सप्तमी बहुवचनमेव अत्र सुप् खरवसानयोः इत्येव सिद्धेः नियमार्थः एव एषः विधिः। एवं खलु? नाम किमुच्यते सूत्रेण? तत्र सूत्रार्थं पश्यामः। सप्तमी बहुवचने रोः एव विसर्जनीयः नान्यरेफस्य। एवं खलु? नाम विसर्जनीयस्य विधानमेव खलु कर्तव्यं। रोः विसर्गः एव कर्तव्यः। यदि पदान्ते नाम पदावसाने विद्यमानस्य अथवा खरिपरतः विद्यमानस्य, तर्हि सः विसर्गस्तु तत्र खरवसानयोर्विसर्जनीयः इत्यनेन एव खलु सिद्ध्यति।
किमर्थं खरवसानयोर्विसर्जनीयः इत्यनेन प्राप्तौ सत्यामपि इदं सूत्रमत्र आरभ्यमाणं वर्तते। रोः विसर्गः खलु उच्यमानः वर्तते एतेन, अतः तत्तु खरवसानयोः इत्यादिना सूत्रेण एव सिद्ध्यति। तर्हि किमर्थः अयं विधिः इति चेत् वयं जानीमः, एकः न्यायः अस्माभिः पठितः वर्तते, सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति इति। यदि गतसूत्रेण एव सिद्धिः जाता तर्हि आरभ्यमाणः यः विधिः सः विधिः नियमाय भवति। एवं खलु। तर्हि नियमः कः इति चेत् रोरेवेति कथयति। नाम खरिपरतः यदि रेफस्य विसर्गः वक्तव्यः तर्हि तस्य रेफस्य विसर्गः तस्य एव वक्तव्यः यः रेफः रोः सकाशात् लब्धः वर्तते। रु इत्यस्य अनुबन्धलोपात् परं यः रेफः लब्धः भवति, नान्यस्य। चतुर् इति शब्दे तु तथा नास्ति। चतुर् इति शब्दे यः रेफः वर्तते सः तु रोः सकाशात् न लब्धः वर्तते। एवं खलु। सः रेफः तु उरन् नाम तदेव औणादिकः प्रत्ययः चतेरुरन् इति कृतः, तस्य उर् इति अवशिष्यते, तस्मात् लब्धः वर्तते अयं रेफस्तु। अतः प्रकृते खरवसानयोर्विसर्जनीयः इत्यस्य निमित्तानि सन्ति चेदपि प्रवृत्तिर्न भवति रोः सुपीति नियमारम्भसामर्थ्यात्। एवं किल। अतः तदेव अत्र यद्यपि गीर्षु धूर्षु इत्यादीनि उदाहरणानि साधयिष्यन्ते, नाम प्रत्युदाहरणानि अन्यानि अपि सन्ति। उदाहरणानि तु पयस्सु सर्पिष्षु यशस्सु इत्यादीनि अन्यानि अपि उदाहरणानि अस्माभिः अनुपदमेव द्रक्ष्यन्ते। समीचीनं। कथयति अग्रे, विपरीतनियमस्तु न। एवं खलु। विपरीतनियमः तु अत्र न भवति। नाम रोः सुपि एव विसर्जनीयः इति विपरीतनियमस्तु न अत्र भवति। नाम रुः यः वर्तते तस्य सुपि परतः एव विसर्जनीयः भवति। एतादृशः विपरीतनियमः नावगन्तव्यः अत्र। कश्चन वदेत् किं सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। तर्हि सः कथयेत् अस्तु अत्र नियमः एव कर्तव्यः खलु। अहमत्र एतं नियमं पश्यामि। कं नियमं? रोः सुपि एव विसर्जनीयः। रुः यः वर्तते तस्य रेफस्य तदा एव विसर्जनीयः भवति यदा सुप् परतः भवति। एवं चेत् रामः इत्यादिषु तु तत्र रोः सकाशात् लब्धस्य रेफस्य विसर्गः एव न स्यात्, यतः ततः परतः सुप् नास्ति, सः तु स्वयं सुप् वर्तते इति विपरीतनियमः अत्र न कर्तव्यः। कुतः कथयति? हलोऽनन्तरा संयोगः इत्यादि निर्देशात्। नाम यदि इति निर्देशात् नाम यदि भवान् तत्र रोः सुपि एव विसर्जनीयः भवति इति कथयति इति एतादृशं विपरीतनियमम् अत्र यदि भवान् गृह्णाति तर्हि हलः अनन्तराः, हल् जस् अनन्तराः, हल् अस् अनन्तराः, हलस् अनन्तराः, हल् रु अनन्तराः, हल् ऋ अनन्तराः, हल् रु इत्यस्य उ उत्वम् विधाय तत्र यथा शिवोर्च इति साधितं तद्वत् हलोऽनन्तराः संयोगः इति। समीचीनं। तर्हि तत्र
अग्रेपि पश्यन्तु अनन्तराः संयोगः वस्तुतः अत्र विचारः नास्ति हलोनन्तरः इत्यत्र विचारः नास्ति इति मम भाति अन्तराः संयोगः इत्यत्र विचारः अस्ति वा न वा अनन्तराः संयोगः इत्यत्र पश्यन्तु अनन्तराजस् अनन्तरास् पूर्वसवर्णदीर्घः भवति खलु सस्य ऋत्वं भवति अनन्तर्र संयोगः ऋ इत्यस्य विसर्गः भवति केन खरवसानैर्विसर्जनीयः अनन्तराः संयोगः इति सूत्रकारेण प्रयोगः कृतः वा न वा एवं सुप् भिन्ने सकारे परे अर्थात् संयोग इति शब्दस्य सकारे परतः विसर्गः कृतः वा न वा कृतः तर्हि प्रकृते भवान् रोः सुपि एव विसर्जनीयः भवति इति एतं विपरीतनियमं स्वीकर्तुं न शक्नोति अतः अत्र नियमः कः स्वीकर्तव्यः सप्तमी बहुवचने रोः एव विसर्जनीयः नान्यरेफस्य तावदेव इतोपि अतिरिक्तः नियमः अत्र न स्वीकर्तव्यः अन्यथा सूत्रकारस्य अनन्तराः संयोगः इत्यत्र यः विसर्गः कृतः वर्तते सः विसर्गः व्यर्थः स्यात् वा न वा इति काचित् स्पष्टता अस्माकं कृते व्याख्यात्रा कारिता तत्त्वबोधिन्याम् इतोपि स्पष्टम् उक्तमस्ति भवन्तः पश्यन्तु रोः सुप्येव विसर्जनीयः इति विपरीतनियमस्तु इह न भवति हलोनन्तराः संयोगः इत्यादिनिर्देशात् इति समीचीनम् अग्रे कथ्यते षत्वमिति नाम चतुर्सु आदेशप्रत्यययोः इत्यनेन इति शेषः नाम तेन सूत्रेण षत्वं भवति चतुर्षु इति रूपं सिद्धं भवति तदेव कथयति अग्रे रेफः इण्त्वेन नाम रेफः इण् प्रत्याहारे अन्तर्भवति परेण णकारेण इण् प्रत्याहारः गृह्यते अतः रेफस्य इण्त्वेन ततः परत्वात् इति भावः नाम इणः परत्वात् प्रत्ययावयवस्य सुप् इत्यस्य सकारस्य षत्वं भवति इति समीचीनम् अग्रे कथयति षस्य द्वित्वे इति मूले पश्यन्तु षस्य द्वित्वे प्राप्ते नाम केन द्वित्वं प्राप्तं भवति तदुच्यते अचोरहाभ्याम् इत्यनेन इति शेषः अचोरहाभ्यां द्वे इत्यनेन सूत्रेण अत्र षकारस्य द्वित्वं सम्प्राप्तं भवति सम्यक् कथयति परन्तु तद् नापेक्षितं यतः चतुर्षु इति षकारद्वयोपेतः प्रयोगः अनपेक्षितः अनिष्टश्च अतः अचोरहाभ्यां द्वे इति यत् प्राप्तं वर्तते तस्य उपायः कश्चन कर्तव्यः तदर्थम् अग्रे सूत्रमुच्यते शरोचि सूत्रे शरः इति प्रथमं पदं भवति तदिदं षष्ठ्यन्तं पदं भवति नाम षष्ठीविभक्तेः एकवचनान्तं भवति तत्र अचि इति द्वितीयं पदं भवति अच् इत्यस्य सप्तमी विभक्तेः एकवचनान्तं भवति इति जानीमः कथयति अग्रे व्याख्यातारं पश्यामः अचोरहाभ्यां द्वे इत्यतः द्वे इति नादिन्याक्रोशे पुत्रस्य इत्यतः नेति च अनुवर्तते अर्थात् द्वे न इत्यनयोः द्वयोः अत्र अनुवर्तनं भवति इति भावः सम्यक् कथयति तदाह अतः कथयति किम् अचिपरे इत्यादिना नाम सूत्रार्थं कथयति मूले पश्यामः अचिपरे शरो न द्वे स्तः नाम अचः परतः यदि शर् भवति तर्हि तस्य द्वित्वं न भवति इति भावः समीचीनं कथयति तथा च चतुर्षु इति एकषकारमेव रूपम् इति इत्यतः वयम् अग्रे पठिष्यामः तथा च इत्यतः यतः एतत् सूत्रसम्बद्धम् अपि च एतदुदाहरणसम्बद्धम् अग्रे किञ्चित् इतोपि कथयिष्यते अद्यतनपाठः
तावत् अत्रैव उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुंलिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः नवमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।